पारक विश्वरायक्रवासर करयु मे श्री स्वामेरत अवतार पायि मां ब्रह्मा परम सुखदा केवल ज्ञानमूर्ति

आजम पलजम परमं स्नानात श्री सद्गुरु स्वामी समर्थ महाराज देवता व्योनवा गृत स्नानं समरपयामि गृत स्नानान्तरेण शुद्धो गृत स्नानं समरपयामि सकल पूजाते सर्व उपचाराते गंध पुष्पं समरपयामि पूर्वक नमस्कारं करोमि um oh my do रामो नत्वारि वाक्पदाणि त्वं गुणत्राती देहत्रातीता त्वं कालत्रातीता त्वं मूलाधारशीतोष नित्यं त्वं शक्ति त्वं योगिनो दायञ्च नित्यं त्वं ब्रह्मा सं विष्णो षं रुद्रा सं वायुष् सूर्यासं चन्द्रुर्वं धृणादिनाति तदनन्तरम् अनुस्वारः परपरा

ृत लंबोदरम शुरू कणक रक्त वाचं रक्त गंधांगं रक्त ओम पूर्ण ब्रमाये परमा साय धीमहे स्वामी प्रचोदया श्री सद्गुरु स्वामी समर्थ महाराज देवता व्यो नमः मन्द्रपुष्पाञ्जले समरपयामि गुरु स्वामी समर्थ महाराज देवता व्यो नमः प्रार्थनापूर्वक नमस्कारं करोमि हरि ओं तत्स हरि ओं तत्स हरि ओ